पाच्छता ओम पुण्याहं भवन्त अब्रुवन्त पुण्याहमस्त पुण्याहं स्वस्तिं भवन्त अब्रुवन्त पुण्याहि स्वस्ति पुण्याहं वृद्धिं भवन्त अब्रुवन्त कर्मरुध्यता वृद्धिः समृद्धिः अस्तु प्रीयतां प्रीयतां भगवान् प्रजापतिः ओम शांतिः अस्तु पुष्टिः अस्तु तुष्टिः अस्तु अविघ्नम् अस्तु आयुष्यम् अस्तु आरोग्यमस्तु ऐश्वर्यमस्तु धनधान्यादिसमृद्धिः अस्तु गोब्राह्मणेभ्यः शुभं भवतु ईशान्यामभिर्देशे अरिष्टमस्तु आग्नेयामपापं तत्त्वजहदस्तु सर्वाः सम्पदः सन्तु सर्वशोभनमस्तु शान्तिः पुष्टिस्तुष्टिश्शास्तु कुम्भजलं कुम्भे निष्काप्य ॐ इमं मे वर्णस्वदीहमद्याजव्रयात् त्वामुस्तिराचके तत्त्वायां ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः अहीडमानो वृणे हवोद्यदशकं समान आयुष्मोषीः वर्णाग्नमहावायुधाभ्यः सर्वाभ्यो देवताभ्यो नमो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि प्रेणिपदाभ्यः ततो धर्मानि धारयन् पादयोः पाद्यं पाद्यं समर्पयामि आवः पुनन्त पृथिवी भूतावनातमां पुनन्तु ब्रह्मणस्पतिर्ब्रह्मभूतावनातमां हस्तयोः अर्घ्यमर्घ्यं समर्पयामि षण्णा देवीरन्तय आपो भवन्तु पीतये शञ्योर्विस्रवन्तनः मुखे आस्तीं समर्पयामि शुद्धोदकस्नानं समर्पयामि अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा दर्शिः देवस्य त्वासविदुः प्रसवेष्टिनार्बाहुभ्यां पूष्णास्ताभ्यागं सरस्वत्यै वाचो यन्त्रयन्त्रेणाग्ने स्वा साम्राज्येनाभिषिञ्चामिन्द्रस्य त्वा साम्राज्येनाभिषिञ्चां बृहस्पते स्वा साम्राज्येनाभिषिञ्चामि भूर्भुवस्सवो शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानानन्तरम् आचमनीयं समर्पयामि वस्त्रार्थे वासवासाः परिवीत आगात् समुश्रेयान् भवति जायमानः तन्धीरासक्तवयो वन्नयन्ति स्वादयो मनसा देवयन्तः वस्त्रार्थे अक्षतान् समर्पयामि विघ्नोपवीतं परमं पवित्रं प्रजापतेर्यत्सहजं प्रस्ताद् आयुष्यमग्र्यं प्रतिमञ्जुषभ्रं विघ्नोपवीतं फलमस्तु तेजः विघ्नोपवीत आभरण अलङ्कारार्थे अक्षतान् समर्पयामि गन्धद्वारान्तरादर्शान् नित्यपुष्टान् करीषणीः ईश्वरीगं सर्वभूतानां तामिहोपक्रियेश्रियं दिव्यपरिमलगन्धान् धारयामि गन्धस्योपरि हरिद्राचूर्णं कुङ्कुमचूर्णं समर्पयामि पुष्पमालिकान् समर्पयामि पुष्पैः पूजयामि ॐ केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णुवे नमः मधुसूदनाय नमः कृष्णाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः वरुणाय नमः प्रतीक्षे नमः स्वरूपिणे नमः ॐ पपाम्पतये नमः तीर्थराजाय नमः ब्रह्मकाय नमः मत्स्यशृङ्गाय नमः मेघाधिपतये नमः वर्षाधिपतये नमः अनर्कवटिभूषितार्वां वृणार्वां वास्तुर्जार्वां नानाविधपुष्पाणि कृपयामि मेषार्वां वृषभार्वां मित्रार्वां कटकारवां सिंहार्वां कन्यार्वां तुलार्वां वृश्चिकारवां धनशीर्वां मकरार्वां कुम्भार्वां मीनार्वां सद्गुरुसायनाथाय नमः नानाविधपुष्पाणि समर्पयामि आवाहिताभ्यः सर्वाभ्यो देवताभ्यो नमो नमः धूपमाग्रापयामि ॐ दूरदूर्वन्तं दूर्वदिञ्जोऽस्मान् दूर्वदिगन्धोर्भयं भयं धूर्वास्तं देवानां आवाहिताभ्यः सर्वाभ्यो देवताभ्यो नमो नमः धूपमाग्रापयामि प्रत्यक्षस्थापित दीपं सन्दर्शयामि नैवेद्यर्थे ॐ भूर्भुवस्वः सत्यं त्वत्तेन परिषञ्चयामि अमृतमस्तोमृतोस्तरणमसि स्वाहा प्राणाय स्वाहा पानाय स्वाहा ज्ञानाय स्वाहा उदाराय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा ब्रह्मणिमात्मा मृतत्वाय प्रथमात्मने नमः द्वितीयात्मने नमः तृतीयात्मने नमः चतुर्थात्मने नमः प्राणायामादिपञ्चभूतात्मने नमः मधुवातार्ताय ते दक्षिणन्दसिन्धवः माद्वेदेन्नः सन्तोषदेः मधुरक्तमदोषधि मधुमत्पात्युवगुन्दजः मधुद्योरस्तः पिता मधुमान्नो वनस्पतिर्मधुमान्मस्तु सूर्यः माद्वीर्गावो भवन्तु नः मधु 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 सर्वं मधुत्वम् अवाहिताभ्यः सर्वाभ्यो देवताभ्यो नमो नमः नैवेद्यं निवेदयामि पूगीफलसमायुक्तं नागवल्लीदलैर्दं कर्पूरचूर्णसंयुक्तं ताम्बूलं मृदिष्पिता पूगीफलताम्बूलं समर्पयामि हिरण्यगर्भाय नमः सुवर्णप्रदक्षिणां समर्पयामि सर्वोपचारबोधान् समर्पयामि अत सर्वापराधक्षमापणार्थे कर्पूरमङ्गलनीराजनं सन्दर्शयामि ॐ पर्याप्या अनन्तरायाय सर्वस्तोमोतिरा प्रवृत्तमहर्भवति सर्वस्याप्त्यै सर्वस्य चित्यै सर्वमेव तेनाप्नोति सर्वं जयति ॐ ब्रह्मकाय विद्महे पाशहस्ताय धीमहि तन्नो वर्णः प्रचोदयात्
आवाहिताभ्यः सर्वाभ्यो देवताभ्यो नमो नमः। सर्वापराधक्षमापणार्थे कर्पूरमङ्गलनीराजनं सन्दर्शयामि। जय बोलो श्री सद्गुरु साईनाथ महाराज की जय। अवाहिताभ्यः सर्वाभ्यो देवताभ्यो नमो नमः। ध्यानावहना षोडशोपचारपूजां समर्पयामि। पुञ्जाहजपकर्मणे सर्वेभ्यो ब्राह्मणेभ्यो नमः। यूयं पुञ्जाहजपकर्म कुरुध्वं वयं कुर्मः। ॐ तदिक्रान्नोगारसंविष्णोर्स्वस्य वादिनः सुरभिनोमकाकरत्रण आयोगं शिदार्शत आपोहिष्टामयो भवस्तानवोत्ते ददातन महीरणाय चक्षसे यो वश्यवतमोरसस्तस्य पादयति हनः शतीरिव मातरः तस्मादरङ्गमावो यस्य क्षयादिन्वता आपो जनयिता जनः हिरण्यवर्णाश्रयः पावकाया सुजातः कस्य भोजास्विन्द्रः अग्नियागन्वन्दुदरे विरूपास्तान आपश्चिग्गस्यो न भवन्तो या सागं राजावृणो याति मध्ये सत्यानदेवं स्कञ्जनानां मधुश्रुतश्रुतयो या पावकास्तान आपश्चिग्गस्यो न भवन्तो यासां देवादिविगृण्वन्ति पक्षञ्यान्तरिक्षे बहुधा भवन्ति याः पृथिवीं यशोन्दन्ति शुक्रास्तार आपश्चिग्गस्यो न भवन्तो शिवेन वाचक्षुषा पश्यता पश्यवया तनवोपस्पृशदत्तजं मे सर्वागं अग्नीगं रप्सुषदो हवीवो वै वर्चो बलमो जोरिदत्ता पवमानस्य वर्जनः पवित्रेण वितर्षणिः यः पूता सपनातमा पुनन्तमा देवजनाः पुनन्तमनबोधिया पुनन्त विश्व आयवः जातवीत् पवित्रवते पवित्रेण पुनाहिमा शुक्रेण देवदीज्यते अग्ने क्रत्वा क्रतुगुण्डण यत्ते पवित्रवर्तिषि अग्ने विदतमन्तरा ब्रह्मतेन पुनीमहे उपाव्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनते देव्यागात् यस्यै वक्वे स्तनवो वीतपृष्टाः तयामधन्तः सदमाद्येषु वयज्ञस्यामृतयोरयीडा वैश्वानरो रश्मिर्मापनातु पातः प्राणेने शिरोमयो भूः या वा पृथिवी वयसापयोभिः वृदावरे यज्ञये मापनीता बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्दे भवन्मभिः अग्ने दक्षे पुनाहिमा तेन देवा पुरता तेनापो दिव्यं कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानी रद्येति ऋषभिः संवृतकं प्रसन् तस्मै सरस्वती दुहे क्षीरकं सत्तिर्मदूदकं पावमानी स्वस्तेरेः सुदगाहि पयस्वतेः ऋषभिः संवृतोरसः ब्राह्मणे श्रमृतकं हितं पावमानीर्दिशन्तु नः इमं लोकमतो अमं कामां समर्थयन्तु नः देवीर्देवैः समावृताः पावमानी स्वस्तेरेः सुदगाहि कृतश्रुतः ऋषभिः संवृतोरसः ब्राह्मणे श्रमृतकं हितं तेन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रदारेण पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं शताद्यापकं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रस्वनीति सहमापनातु सोमस्वस्त्यावरणस्समीत्या यमो राजा प्रमणाभिः पुनातु मा जातवेदामोद्धयन्त्यापनातु ॐ भूर्भुवस्सुवः तच्छञ्जूरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं षण्णा अस्तद्विपदे षञ्चतुष्पदे ॐ शान्तिश्शान्तिश्शान्तिः ॐ पृथिवी शान्ता साग्निवा शान्ता सावे शान्ता शुचकं समयत अन्तरिक्षकं शान्तं तद्वायुना शान्तं तन्मे शान्तकं शुचकं समयत यौ शान्ता साधिक्येन शान्ता सा मे शान्ता शुचकं शमयत पृथिवी शान्तिरन्तरिक्षकं शान्तिर्यौ शान्तिर्दिशश्शान्तिर् अवान्तर्दिशाश्शान्तिरग्निश्शान्तिर्वायुश्शान्तिरादित्यश्शान्ति चन्द्रमाश्शान्तिर्नक्षत्राणि शान्तिरापश्शान्तिरूषधयश्शान्तिर्मनस्पतयश्शान्तिर्गौश्शान्तिर्दाशान्तिरस्पश्शान्तिब्रह्मशान्ति ब्राह्मणश्शान्तिश्शान्तिरेव शान्तिश्शान्तिर्मे अस्तु शान्तिः तयाहकं शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः एह श्रेश्च ह्रीश्च धृतिश्च तपो वेदा प्रतिष्ठा श्रद्धा सत्यं धर्मस्थिता निमोत्तिष्ठन्तमनोत्तिष्ठन्त मामागश्रेश्च ह्रीश्च धृतिश्च तपो वेदा प्रतिष्ठा श्रद्धा सत्यं धर्मस्थिता निमामाः शिशुः उदायुषा स्वायुषो दोषदीनागुं रसीनोत्पद्यन्यस्तिशिष्मेण तुस्तावमृतागुं हनु तच्छक्षरदेवहितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदश्रुतं दीवेम शरदश्रुतं नन्दाम शरदश्रुतं मोदाम शरदश्रुतं भवाम शरदश्रुतकं गृणवाम शरदश्रुतं प्रब्रवाम शरदश्रुतमनीतास्याम शरदश्रुतं जोष्टसूर्यं दृशे यमुदगान् महतोर्नवात् विभ्राजमानस्तरिजस्य मध्यात् समावृषभो लोहिताक्षः सूर्यो विपश्चिन्मनसा पुनातु
ब्रह्मणश्च तन्यसि ब्रह्मण आनीश्च ब्रह्मण आववनमसिदारितीयं पृथिवीं ब्रह्मण महीदारितवेदेन महदन्तरिक्षं दिवं दादार पृथिवीकं सदेव यदहं वेद तदहं दारयाणि मामद्वेदो दिविसृसत् मेधामनीषेवाविशदागं समीति भूतस्य भव्यस्यावरुध्ये सर्वमागिरयाणि आभिर्गीर्भिर्यदतो नवूनमाप्यायि हरिवो वर्धमानः यदा स्तोतृभ्यो महिगोत्रारुधासि भूयिष्ठवाजो अदते स्याम ब्रह्मप्रावादिष्मतन्नो माहासीत् ॐ शान्तिः ॐ यज्ञेन यज्ञमयसन्तदेवाः तानि सर्वाणि प्रथमान्यासन् ते हनाकं मदिवानस्तदन्ते यत्र पूर्वे साध्या सन्ति देवाः अवाहिताभ्यः सर्वाभ्यो देवताभ्यो नमो नमः यथा सर्वदास्तानं प्रतिष्ठापयामि शोभनार्थे क्षेमाय पुनरागमनाय च ॐ इति प्रणवेन कुम्भमुत्थाप्य ॐ प्राच्यां देवा वासुदेवो वाक्यन्तां छायात्मकप्रवत्सविद्यां विद्यां दूर्धाय प्रतिष्ठां प्रवर्त अच्छिद्रप्रजया भूया सम्मापरा देतिमध्यः ॐ देवस्य स्वामी विष्णो और बाहुभ्या आम पुष्टो सरस्वती मातो यंत्र यंत्री नाग्नि स्वा साम्राज्ञी नाभिंचामिन्द्रस्य स्वा साम्राज्ञी नाभिंचामि साम्राज्ञीनाभिषिञ्चामि भूर्भुवस्सवो भूर्भुवस्वः ॐ अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्परेत् पुण्डरीकाक्षं समास्यामभ्यन्तरश्रीः देवस्य त्वा सवित्रसवीष्मिनो ओर्बाहुभ्याः ओष्णो हस्ताः सरस्वती मातो यन्त्रयन्त्रेणाग्नि स्वा साम्राज्ञीनाभिषिञ्चामि ॐ ममाग्निवच्चो भवेष्मस्त्वयन्त्रे नारास्मं देवा सत्यं च यन्दरिगतः पुनस्ते महिषां चित्तं रघुधाग्नेशत धाता धातना भूतस्पतिर्देवकं सवितारमभिमादिशाम् इमं यज्ञमस्तिनो भावहस्पतिर्देवास्मान् पुरुद्यचारो महिषः शर्मयकं सदस्मिन् भवेत् तत्पुरुक्षु सनः प्रजाये हरियश्वमृगेन्द्रमानोरीशोभापरादाः एव समत्नामते भवन्निर्भावभादापरीकार सवो रुद्रा आदित्या परिस्पृशं वोग्रं चेत्तारमधिरागमक्रन् अर्वाञ्चमिन्द्रममुतो हवामहेयो भोजित्तरजितश्चरित्यः इमन्नो यज्ञं विहवेजुषस्वास्य पर्वो हरिवो वीधिनं त्वाम् अग्नेर्मन्वे प्रथमस्य प्रदेशसूयं पाञ्चजन्यं वहमस्समिन्दते विश्वस्यां समीमहे सनो मञ्चत्वकं सः यस्येथं प्राणं निविशद्यते तृतीयस्य धातं जनमानं च केवलं स्तौं यज्ञिन्नातितोजो हवेमितो नो मञ्चतमागसः प्राणानायं या मृतं ब्रह्मा भूतवस्त्रों गुरोच्चरितायै मंगलविशेषेण विशिष्टायां स्यां शुद्धो श्रीभृदाग्न्या भगवत्कैङ्कर्यरूपं तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीवतीदेङ्ग्रीं स्मरामि श्रीगुरुभ्यो नमः हरिः ओं गुरोच्चरितायै मंगलविशेषेण विशिष्टायां स्यां शुद्धो श्रीभृदाग्न्या भगवत्कैङ्कर्यरूपं सद्गुरुसायिनाथस्वामिनः आलयनिर्माणकाले विमानगोपुरा कलशदेवताराधनं करिष्येति सङ्कल्प्यापोस्पृश्यापोन्द्रं परिज्ञानं प्रथमं प्रस्ताद्विसीमतसृजो वीन आवः स बुद्ध्यापमास्य विष्टास्पष्टयोनिवसतश्च विवः नाके सुपर्णमुपयत्पन्तं मृदा वीरन्तोऽभ्यजित्य दत्त्वा
हिरण्यपक्षं वर्णस्य दूतं यमस्य यो नौ शुकनं वरण्यम् आप्यायस्वसमेतते विश्वस्तो वृष्ण्यं ववावाजस्य सङ्गते यो रुद्राग्नो योऽप्सयो श्रीशयो रुद्रो विश्वा भुवनानि विशतस्मै रुद्राय नमोऽस्तु अत मार्गो प्रदेवताभ्यो नमः भूर्भुवस्त्रां ॐ इदं विष्टरविक्रवीत्वेधानदीर्घं समूलमस्य वागं परि युसायरास्वामी नमः मार्गो प्रदेवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि ॐ आधारशक्ति नमः ॐ कूर्माय नमः दक्षिणे क्षीरोदगे नमः ॐ सिंहाय नमः ॐ सिंहासनस्याग्नेयकोणे कूर्माय नमः नैऋत्यकोणे ज्ञानाय नमः वायुव्यकोणे वैराग्याय नमः ईशान्यकोणे ऐश्वर्याय नमः पूर्वदिशे धर्माय नमः दक्षिणदिशे ज्ञानाय नमः पश्चिमदिशे वैराग्याय नमः उत्तरदिशे नैश्वराय नमः पीठमध्ये मूलाय नमः नाळाय नमः पत्रेभ्यो नमः केसरेभ्यो नमः कर्णिकायै नमः कर्णिकामध्ये संसत्त्वाय नमः रं रजसे नमः तं तमसे नमः सूर्यमण्डलाय नमः सूर्यमण्डलाधिपतये ब्रह्मणे नमः सोममण्डलाय नमः सोममण्डलाधिपतये विष्णवे नमः वह्निमण्डलाय नमः वह्निमण्डलाधिपतये ईश्वराय नमः मध्ये सद्गुरुसाईनाथस्वामिने नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि पूर्वदिशि धर्माय नमः दक्षिणदिशि ज्ञानाय नमः पश्चिमदिशि वैराग्याय नमः उत्तरदिशि अनेश्वराय नमः पीठमध्ये मूलाय नमः नाळाय नमः पत्रेभ्यो नमः केसरेभ्यो नमः पूर्वद्वारे द्वारश्विके नमः ॐ जयाय नमः विजयाय नमः दक्षिणद्वारे द्वारश्विके नमः ॐ नन्दाय नमः ॐ सुनन्दाय नमः पश्चिमद्वारे द्वारश्विके नमः ॐ फलाय नमः ॐ प्रबलाय नमः उत्तरद्वारे द्वारश्विके नमः ॐ कुमुदाय नमः कुमुदाक्षाय नमः तन्मध्ये नवरत्नखचित दिव्यसिंहासनस्योपरि सद्गुरुसाईनाथस्वामिने नमः नानाविधपरिमलपत्रपुष्पाणि समर्पयामि ॐ अनन्ताय नमः ॐ वासुकिने नमः ॐ दक्षाय नमः ॐ कार्कोटकाय नमः ॐ शङ्खमालाय नमः ॐ गुलिकाय नमः ॐ पद्मासनाय नमः ॐ अनन्ताय नमः ॐ ज्ञानाय नमः ॐ वैराग्याय नमः ॐ ऐश्वर्याय नमः ॐ अनन्तासनाय नमः ततोर्ध्वे सिंहाय नमः सिंहासनस्य ॐ योगासनाय नमः ॐ पद्मासनाय नमः ॐ विमलासनाय नमः ततोर्ध्वे कायाय नमः ॐ ततोर्ध्वे श्री सद्गुरुसाईनाथस्वामिने नमः विमानगोपुरदेवताभ्यो नमः नानाविधपरिमलपत्रपुष्पाणि समर्पयामि आवाहित